जन्वर्वाणी। मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभितां ज्ञातारं विश्वतत्त्वानां वन्दे तत्गुणलब्धये। त्रैकाल्यं द्रव्यषट्कं नवपदसहितं जीवषट्कायनेशा पञ्चान्ये चास्तिकाया प्रतिसमिति गति ज्ञानचारेन्द्रभेदाः इत्येतन्मोक्षमूलम् त्रिभुवनमहिते प्रोक्तमर्हद्भिरीशैः प्रत्येति श्रद्दधाति स्पृशति च मतिमान्यः स वै शुद्धदृष्टि। सिद्धे च यप्पसिद्धे चौविहाय दाहिनाफलं पत्ते वन्दिता अर्हन्ते वोच्छम् आराहणाकमसो वोच्चोवणमोच्चवणम् निवहनं साहणं नीक्षरणं दंसननाणचरितं तवाणमाराहणाभणिया। सम्यक् दर्शनज्ञानं चरित्राणि मोक्षमार्गः तथार्थश्रद्धानं सम्यक् दर्शनं तन्निसर्गादधिगमात्वा जीवा जीवास्रवबन्धसंवरनिर्जरा मोक्षास्तत्त्वम् नामस्थापना द्रव्यभावतस्तन्यासः प्रमाणनयैरधिगमः निर्देशस्वामित्वसाधनाधिकरणस्थितिविधानतः सत्सङ्ख्याक्षेत्रस्पर्शन कालान्तरभावाल्पबहुत्वैश्च मतिश्रुतावधि मनः पर्ये केवलानि ज्ञानं तत्प्रमाणे आद्ये परोक्षं प्रत्यक्ष मन्यत् मतिः स्मृतिः संज्ञा चिन्ताभिनिवो इत्यनर्थान्तरं तदेन्द्रियानेन्द्रियनिमित्तम् अवग्रहे हावाय धारणाः बहुविधक्षिप्रान् स्मृतान् तत्पूर्वाणां सेत्राणाम् अर्थस्य व्यञ्जनस्यावग्रहः न चक्षुरनेन्द्रियाभ्यां श्रुतं मतिपूर्वन्त्वनेकद्वादशभेदं भवप्रत्ययोवधिर्देवनारकाणां श्रेयोपशम निमित्तः षड्विकल्पः शेषाणां ऋजुविपुलमति मनः पर्ययः विशुद्ध्यप्रतिपाताभ्यां तद्विशेषः विशुद्धिक्षेत्रस्वामी विषयेभ्यो वधि मनः पर्ययोः मतिश्रुतियोर्निबन्धो द्रव्येष्वसर्वपर्यायेषु रूपीष्ववधेः तदनन्तभागे मनः पर्ययस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदे कस्मिन्नाचतुर्भ्यः मतिश्रुतावधियो विपर्ययश्च सदसतो रविशेषाद्यत्रच्छोपलब्धेरुन्मत्तवत् नैवं संग्रह व्यवहारर्जुसूत्रशब्दसमभिरूढैवं भूतानयाः इति तत्त्वार्थसूत्रे मोक्षशास्त्रे प्रथमोऽध्यायः। नमो नमः। उपशमिकक्षायिको भावो मिश्रश्च जीवस्य स्वतत्त्वमौदैकपारिणामिकौ च द्विनवाष्टादशैकविंशतित्रिभेदा यथाक्रमं सम्यक्त्वचारित्र्ये ज्ञानदर्शनदानलाभभोगोपभोगवीर्याणि च ज्ञानाज्ञानदर्शनलब्धयश्चतुस्त्रिपञ्चभेदाः सम्यक्त्वचारित्रसंयमाश्च गतिकषायलिङ्गमिथ्यादर्शनाज्ञानासंहितासिद्धलेश्याश्चतुश्चतुस्त्रे जीवभव्याभव्यत्वानि च उपयोगो लक्षणं सद्विविधोष्टचतुर्भेदः संसारिणो मुक्ताश्च समनस्का मनस्काः संसारिणस्त्रसस्थावराः पृथिव्यप्तेजो वायु वनस्पतयः स्थावराः
त्विन्द्रियादयस्त्रसाः पञ्चेन्द्रियाणि विविधानि निर्वृत्युपकरणे द्रव्येन्द्रियं लब्ध्युपयोगौ भावेन्द्रियं स्पर्शन रसनघ्राण चक्षुः श्रोत्राणि स्पर्शरसगन्धवर्णशब्दास्तदर्थाः श्रुतमनीन्द्रियस्य वनस्पत्यन्तानामेकं कृमिपिपीलिका भ्रमरमनुष्यादीनामेकैकवृद्धानि संज्ञिनः समनस्काः विग्रहगतौ कर्मयोगः अनुश्रेणी गतिः अविग्रहा जीवस्य विग्रहवती च संसारिणः प्राक् चतुर्भ्यः एकसमया विग्रहा एकं द्वौ त्रीन् वा नाहारकः सम्मूर्च्छन् गर्भोपपादा जन्म सचित् शीत संवृताः सेतरा मिश्राश्चैकशस्तत्योनयः जरायु चान्दच्पोतानां गर्भः देवनारकाणामुपपादः शेषाणां सम्मूर्च्छनम् औदारिक वैक्रीकाहारक तेजस्कार्मणानि शरीराणि परं परं सूक्ष्मं प्रदेशतो संख्ये गुणं प्राप्त तेजसात् अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदे कस्मिन्ना चतुर्भ्यः निरुपभोग मन्त्यं गर्भ सम्मूर्च्छनज मात्यम् औपपादिकं वैक्रियकं लब्धि प्रत्ययञ्च तेजस्मपि शुभं विशुद्धमव्याघाते चाहार्यकं प्रमत्त संयतस्यैव नारक सम्मूर्छिनो नपुंसकानि न देवाः शेषास्त्रिवेदाः औपपादिक चर्मोत्तम देहा संख्ये वर्षायुषो नपवर्त्यायुषः इति तत्त्वार्थसूत्रे मोक्षशास्त्रे द्वितीयोऽध्यायः। नमो नमः। रत्नशर्कराबालुका पङ्कधूम तमो महातमः प्रभा भूमयो घनाम्बो वाताकाश प्रतिष्ठाः सप्ताधोधः तासु 30 पंचविंशति पंचदश दश त्रिपञ्चोनैकनरकशतसहस्राणि पञ्च चैव यथाक्रमम् नारकानित्याशुभतरलेश्या परिणाम देहवेदना विक्रियाः परस्परोदीरितदुःखाः संक्लिष्टासुरोदीरितदुःखाश्च प्राक् चतुर्थ्याः तेष्वेकत्रिसप्तदश सप्तदश द्वाविंशति त्रयस्त्रिंशत् सागरोपमा सत्त्वानां परास्थितिः जम्बूद्वीप लवणोदादयः शुभनामानो द्वीपसमुद्राः द्विर्विष्कम्भाः पूर्वपरिक्षेपिणो वलयाकृतयः तन्मध्ये मेरुनाभिर्वृत्तो योजनशतसहस्रविष्कम्भो जम्बूद्वीपः भरत हैमवत हरिविदेह रम्यक हैरण्यवतैरावतवर्षाः क्षेत्राणि तद्विभाजिनः पूर्वापरायता हिमवन्महाहिमवन्निषधनील रुक्मी शिखरिणो वर्षधर पर्वताः हेमार्जुन तपनीय वैडूर्य रजत हेममयाः मणि विचित्र पार्श्वा उपरि मूले च तुल्य विस्ताराः पद्म महापद्म तिकिंच केसरी महापुंडरीक पुंडरीका हृदास्तेषामुपरि प्रथमो योजन सहस्रायामस्तदर्ध विष्कम्भो हृदः 10 योजनावगाहः तन्मध्ये योजनं पुष्करम् तद्विगुणद्विगुणार्हदाः पुष्कराणि च तन्निवासिन्यो देव्यः श्री ह्री धृति कीर्ति बुद्धि लक्ष्म्यः पल्योपमस्थितयः ससामानिक परिषत्काः गंगा सिन्धु रोहित द्रोहितास्य हरिद्धरिकान्ता सीता सीतोदा नारी नरकान्ता सुवर्णरूप्यकूला रक्ता रक्तोदाः सरितस्तन्मध्यगाः द्वयोर्द्वयोः पूर्वाः पूर्वगाः शेषास्त्वपरगाः 14 नदी सहस्र परिवृता गंगा सिन्धवादयो नद्यः भरतः 25 पंचयोजन शतविस्तारः षट्चैकोनविंशति भागा योजनस्य तद्विगुण विस्तारा वर्षधर वर्षा विदेहान्ताः उत्तरा दक्षिण तुल्याः भर्तैरावत्योर्वृद्धिर्हासौ षट्सम्याभ्यामुत्सर्पिण्यवसर्पिणीभ्यां ताभ्यामपरा भूम्योऽवस्थिताः एकदद्वित्रिपल्योपमस्थितयो हैमवतकहारी वर्षक दैव कुर्वकाः तथोत्तराः विदेहेषु संख्ये कालाः भरतस्य विष्कम्भो जम्बूद्वीपस्य 90 शतभागः
व्यर्थात्की खण्डे पुष्करार्थे च प्राङ्मानुषोत्तरान् मनुष्याः आर्यां लेच्छाश्च भर्तैरावत् विदेहाः कर्मभूमियो यत्र देव कुरुत्तर कुरुभ्यः त्रिस्थिते परावरे त्रिपल्योपमान्तरमुहूर्ते तिर्यग्योनि जानाञ्च इति तत्त्वार्थसूत्रे मोक्षशास्त्रे तृतीयोऽध्यायः। नमो नमः। देवाश्चतुर्निकायाः आदितस्त्रिषु पीतान्तलेश्याः दशाष्टपञ्चद्वादश विकल्पाः कल्पोपपन्नपर्यन्ताः इन्द्रसामानिकत्रायस्त्रिंश पारिषदात्मरक्षलोकपालानेक प्रकीर्णकाभियोग्य किल्बिषिकाश्चैकशः त्रायस्त्रिंश लोकपालवर्ज्याभ्यन्तरज्योतिष्काः पूर्वयोर्द्वीन्द्राः कायप्रविचारा ऐशानात् शेषाः स्पर्शरूप शब्द मनः प्रविचाराः परे प्रविचाराः भवनवासिनो सुरनाग विद्युत् सुपर्णाग्नि वातस्तनितो दधि द्वीप्तिकुमाराः व्यन्तराः किन्नर किंपुरुष महोरक गन्धर्व यक्ष राक्षस भूत पिशाचाः ज्योतिष्काः सूर्या चन्द्रमसौ ग्रह नक्षत्र प्रकीर्ण तारकाश्च मेरु प्रदक्षिणा नित्यगतियो नृलोके तत्कृतः कालविभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपर्युपरि सौधर्मैशान् सानत्कुमार महेन्द्र ब्रह्म ब्रह्मोत्तर लान्तव कापिष्ट शुक्र महाशुक्र शतार सहस्रारे श्वानत प्राणतयो रारणाचितयोर्नवसु ग्रैवेयकेषु विजय वैजयन्त जयन्ता पराजितेषु सर्वार्थ सिद्धौ च स्थिति प्रभाव सुखत्युतिलेश्या विशुद्धीन्द्रियावधि विषयतोऽधिकाः गति शरीर परिग्रहाभिमानतो हीनाः पीत पद्म शुक्ललेश्यादित्रिशेषेषु नाग्रैवेयकेभ्यः कल्पाः ब्रह्मलोकालया लौकान्तिकाः सारस्वतादित्यवहन्यरुण गर्दतोय तुषिता व्यापाधारिष्टाश्च विजयादिषु द्विचर्माः औपपादिक मनुष्येभ्यः शेषास्तिर्यग्योनयः स्थितिरसुरनाग सुपर्ण द्वीप शेषाणां सागरोपम त्रिपल्योपमार्थहीनमिताः सौधर्मैशानयोः सागरोपमेधिके सानत कुमार महेन्द्रयोः सप्त त्रिसप्तनवैकादश त्रयोदश पञ्चदशभिरधिकानि तु आर्णाच्युतादूर्ध्वमैकैकेन नवसु ग्रैवेयकेषु विजयादिषु सर्वार्थसिद्धौ च अपरापल्योपमधिकम् परतः परतः पूर्वा पूर्वानन्तरा नारकाणाञ्च द्वितीयादिषु 10 वर्षसहस्राणि प्रथमायां भवनेषु च व्यन्तराणाञ्च परापल्योपमधिकम् ज्योतिष्काणाञ्च तदष्टभागोपरा लौकान्तिकानामष्टौ सागरोपमाणि सर्वेषाम् इति तत्त्वार्थसूत्रे मोक्षशास्त्रे चतुर्थोऽध्यायः। नमो नमः। अजीवकाया धर्माधर्माकाश पुद्गलाः द्रव्याणि जीवाश्च नित्यावस्थितान्यरूपाणि रूपिणः पुद्गलाः आकाशादेकद्रव्याणि निष्क्रियाणि च असङ्ख्येयाः प्रदेशा धर्माधर्मैकजीवानाम् आकाशस्यानन्ताः सङ्ख्येयासङ्ख्येयाश्च पुद्गलानां नाणोः लोकाकाशे वगाहः धर्माधर्मयोः कृत्स्ने एकप्रदेशादिषु भाज्यः पुद्गलानाम् असङ्ख्ये भागादिषु जीवानां प्रदेश संहार विसर्पाभ्यां प्रदीपवत् गतिस्थित्युपग्रहो धर्माधर्मयोरुपकारः आकाशस्यावगाहः शरीर वाङ् मनः प्राणापानाः पुद्गलानां सुख दुःख जीवित मरणोपग्रहाश्च परस्परोपग्रहो जीवानां वर्तना परिणामक्रियाः परत्वापरत्वे च कालस्य स्पर्श रस गन्ध वर्णवन्तः पुद्गलाः शब्द बन्ध सौक्ष्म स्थौल्य संस्थान भेद तमश्छाया तपोद्योतवन्तश्च अणवः स्कन्धाश्च भेद संघातेभ्य उत्पद्यन्ते भेदादणुः भेद संघाताभ्यां चाक्षुषः सद्द्रव्यलक्षणम् उत्पाद व्यय द्रव्ययुक्तं सत् तद्भावाव्ययं नित्यम् अर्पिता नर्पित सिद्धेः स्निग्ध रुक्षत्वात् बन्धः न जघन्य गुणानां
गुणसाम्ये सदृशानां द्व्यधिकादिगुणानां तु बन्धेऽधिकौ पारिणामिकौ च गुणपर्यवत् द्रव्यं कालश्च सोऽनन्तसमयः द्रव्याश्रया निर्गुणा गुणाः तद्भावः परिणामः इति तत्त्वार्थसूत्रे मोक्षशास्त्रे पञ्चमोऽध्यायः। नमो नमः। काय वाङ् मनः कर्मयोगः स आश्रवः शुभः पुण्यस्याशुभः पापस्य स कषाययोः साम्प्रदायिकेर्यापथयोः इन्द्रियकषायव्रतक्रियाः पञ्चविंशति संख्याः पूर्वस्य भेदाः तीव्रमन्दज्ञाताज्ञात भावाधिकरणवीर्यविशेषेभ्यस्तद्विशेषः अधिकरणं जीवाः आद्यन् समरं समारम्भारम्भ योगकृतकालिकानुमत्कषाय विशेषैस्त्रिश्चतुश्चैकशः निर्वर्तना निक्षेप संयोग विसर्गा विचतुर्द्वित्रिभेदाः परम् तत्प्रदोषनिह्नौ मात्सर्यान्तराया साधनोपघाता ज्ञान दर्शनावरणयोः दुःख शोक तापाक्रन्दनवद् परिदेव नान्यात्मपरो भयस्थान्य सद्वेद्यस्य भूत प्रत्यनुकम्पादान् सराग संयमादियोगः क्षान्तिः शौचमिति सद्वेद्यस्य केवलिश्रुत संघ धर्म देवावरणवादो दर्शन मोहस्य कषायोदयात् तीव्र परिणामश्चारित्र मोहस्य व्यवहारम्भ परिग्रहत्वन्नारकस्यायुषः माया तैर्यग्योनस्य अल्पारम्भ परिग्रहत्वं मानुषस्य स्वभावमार्दवञ्च निःशीलव्रतत्वञ्च सर्वेषां सराग संयमा काम निर्जरा बाल तपांसी दैवस्य सम्यक्त्वञ्च योग वक्रता विसंवादनञ्चा शुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शन विशुद्धिर्विनय संपन्नता शील व्रतेष्वनतिचारो भीक्ष्ण ज्ञानोपयोग संवेगो शक्ति तस्त्याग तपसी साधु समाधिर वैयावृत्य कर्णमर्हदाचार्य बहुश्रुत प्रवचन भक्ति रावश्यका परिहानिर्मार्ग प्रभावना प्रवचन वत्सलत्वमिति तीर्थकरत्वस्य परात्मनिन्दा प्रशंसे सदसत् गुणोच्छादनोद्भावने च नीचैर्गोत्रस्य तद्विपर्ययो नीचैर्वृत्त्यनुत्सेकौ चोत्तरस्य विघ्नकरणमन्तरायस्य इति तत्त्वार्थसूत्रे मोक्षशास्त्रे षष्ठोऽध्यायः। नमो नमः। हिंसानृतस्तेया ब्रह्म परिग्रहेभ्यो व्यर्तिर्वृतं देश सर्वतोऽनुमहति तत्स्थैर्यार्थं भावनाः पञ्च वाङ्मनोगुप्तिर्यादान् निक्षेपण समेत्यालोकितपान भोजनानि पञ्च क्रोध लोभ भीरुत्व हास्य प्रत्याख्यानान्यनुवीचि भाषणं च पञ्च शून्यागार विमोचितावास परोपरोधाकरण भैक्ष शुद्धि सधर्मा विसंवादाः पञ्च स्त्री राग कथा श्रवण तन्मनोहरांग निरीक्षण पूर्वरतानुस्मरण व्रश्रेष्ठ रस स्व शरीर संस्कार त्यागाः पञ्च मनोज्ञेन्द्रिय विषय राग द्वेष वर्जनानि पञ्च हिंसादिष्वेहा मुद्रापायावद्य दर्शनम् दुःखमेव वा मैत्री प्रमोद कारुण्य माध्यस्थ्यानि च सत्वगुणाधिक्लिश्यमाना विनयेषु जगत्काय स्वभावौ वा संवेग वैराग्यार्थं प्रमत्तयोगात् प्राण व्यप्रोपणं हिंसा असदभिधान मन्त्रितम् अदत्तादानं स्तेयम् मैथुनमब्रह्म मूर्छा परिग्रहः निशल्यो व्रति अगार्यनगारश्च अनुव्रतो गारी तिक्तेशानर्थ दंड विरति सामायिक प्रोषधोपवासोपभोग परिभोग परिमाणातिथि संविभाग व्रत संपन्नश्च मरणातिकिं संलेखनान् जोषिता शंका कांक्षा विचिकित्सान्य दृष्टि प्रशंसा संस्तवाः सम्यक् दृष्टिरतिचाराः व्रतशीलेषु पञ्च यथाक्रमम् बन्धवदच्छेदाति भारारोपणान्नपाननिरोधाः मिथ्योपदेशरहुव्याख्यान कूटलेखक क्रियान्यासापहार साकार मंत्रभेदाः स्तेन प्रयोक्तदारतादान विरुद्ध राज्यातिक्रम हीनाधिक मानोन्मान प्रतिरूपक व्यवहाराः पर विवाह कर्णिक्वरिका परिग्रहिता गमनानंग क्रीडा कामतीव्राभिनिवेशाः
क्षेत्र वास्तु हिरण्य सुवर्ण धन धान्य दासी दास कुप्य भाण्ड प्रमाणातिक्रमाः ऊर्ध्वाधस्तिर्यक व्यतिक्रम क्षेत्र वृद्धि स्मृत्यन्तराधानानि आनयन प्रेष्य प्रयोग शब्द रूपानुपात पुद्गल क्षेपाः कंदर्भ कौतुकुच्च मोखन्यास मिक्षाधिकरणोपभोग परिभोगा नर्थक्यानि योग दुह प्रणिधानानादर स्मृत्यनुपस्थानानि अप्रत्यवेक्षिता प्रमार्जितोत्सर्गादान संस्तरोपक्रमणानादर स्मृत्यनुपस्थानानि सचित्त संबंध सम्मिश्राभिषव दुह पक्वाहाराः सचित्त निक्षेपाभिधान परव्यपदेश मात्सर्य कालातिक्रमाः जीवित मरणाशंसा मित्रानुराग सुखानुबंध निदानानि अनुग्रहार्थं स्वस्यातिसर्गो दानं विधि द्रव्य दात्री पात्र विशेषात् तद् विशेषः इति तत्त्वार्थ सूत्रे मोक्ष शास्त्रे सप्तमोऽध्यायः। नमो नमः। मिथ्या दर्शनाविरति प्रमाद कषाय योगा बंध हेतवः स कषायत्वात् जीवः कर्मणो योग्यान् पुद्गलानादत्ते सबन्धः प्रकृति स्थित्यनुभव प्रदेशास्तद्विधेयः आद्योज्ञान दर्शनावरण वेदनीय मोहनीयायुर्नाम गोत्रान्तरायाः पञ्चनवत्वयष्टाविंशति चतुर्द्विचत्वारिंशद्विपञ्चभेदा यथाक्रमम् मतिश्रुतावधि मनः पर्यै केवलानां चक्षुरवधि केवलानां निद्रा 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 प्रचला प्रचला प्रचलास्त्यान् ग्रथयश्च स दशद्वेके दर्शन चारित्र मोहनीया कषाय कषाय वेदनीयाख्या स्त्री द्विनव षोडश भेदाः सम्यक् मिथ्यात्व तदुभयान्य कषाय कषायौ हास्य रत्य रतिशोक भय जुगुप्सा स्त्री पुन्न पुंसक वेदा अनंतानुबंध्य प्रत्याख्यान प्रत्याख्यान संज्वलन विकल्पाश्चैकशः क्रोध मान माया लोभाः नारद तैरेख्योन मानुष दैवानि गति जाति शरीरांगोपांग निर्माण बंधन संघात संस्थान संगणन स्पर्श रसगंध वर्णानुपूर्व्या गुरु लघुपघात परघाता तपोद्योतोच्छ्वास विहायो गतयः प्रत्येक शरीरत्रस सुभग सुस्वर शुभ सूक्ष्म पर्याप्ति स्थिरादेयशः कीर्ति सेतराणि तीर्थकरत्वञ्च उच्चैर् नीचैश्च दान लाभ भोगोपभोग वीर्याणाम् आदितस्तिसृणां मन्त्रायस च त्रिंशत् सागरोपं कोटिकोट्यः परास्थितिः सप्ततिर्मोहनीयस्य विंशतिर्नाम गोत्रयोः त्रयस्त्रिंशत् सागरोपमान्यायुषः अपरा द्वादश मुहूर्ता वेदनीयस्य नाम गोत्रयोरष्टौ शेषाणां मन्तर्मुहूर्ता विपाकोऽनुभवः स यथानां ततश्च निर्जरा नाम प्रत्ययाः सर्वतो योग विशेषात् सूक्ष्मैक क्षेत्रावगाः स्थिताः सर्वात्मप्रदेशेष्वनन्तानन्त प्रदेशाः सद्वेद्य शुभायुर्नाम गोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वार्थ सूत्रे मोक्ष शास्त्रे अष्टमोऽध्यायः। नमो नमः। आश्रव निरोधः संवरः स गुप्ति समिति धर्मानुप्रेक्षा परिशः जय चारित्रैः तपसा निर्जरा च सम्यक् योग निग्रहो गुप्तिः ईर्याभाषैषणादा निक्षेपोत्सर्गाः समितयः उत्तम क्षमा मार्दवार्जव शौच सत्य संयम तपस्त्यागा किंचन्य ब्रह्मचर्याणि धर्मः अनित्या शरण संसारैकत्वा न्यत्वा शुच्या स्रव संवर निर्जरा लोकबोधि दुर्लभ धर्म स्वाख्या तत्त्वानुचिन्तन मनुप्रेक्षाः मार्गाच्यवन निर्जरार्थं परिशोधव्याः परिशहाः क्षुत्पिपासा शीतोष्ण दंश मशक नाग्न्या रतिस्थितिचर्या निषद्या शय्या क्रोशवध याचना लाभ रोग तृण स्पर्श मल सत्कार पुरस्कार प्रज्ञा ज्ञाना दर्शनानि सूक्ष्म सांप्राय छद्मस्थ वीतरागयोश् चतुर्दश एकादश जिने वादर सांप्राय सर्वे ज्ञानावर्णे प्रज्ञा ज्ञाने दर्शन मोहान्तराययोर दर्शना लाभौ चारित्र मोहे नाज्ञा रतिस्त्री निषद्या क्रोश याचना सत्कार पुरस्काराः वेदनीये शेषाः एकादयो भाज्या युगपदे कस्मिन्नैकोनविंशतेः सामायिकच्छेदोपस्थापना परिहार विशुद्धि सूक्ष्म सांप्राय यथाख्यातमिति चारित्रम्
अंशनाव मौदर्य वृत्ति परिसंख्यान रस परित्याग विविक्त शय्यासन कायक क्लेशा बाह्यं तपः प्रायश्चित्त विनय वैयावृत्य स्वाध्याय व्युत्सर्ग ध्यानान्युत्तरम् नव चतुर्दश पंचद्विभेदा यथाक्रमं प्राध्यानात् आलोचन प्रतिक्रमण तदुभय विवेक व्युत्सर्ग तपश्चेत परिहारोपस्थापनाः ज्ञान दर्शन चारित्रोपचाराः आचार्योपाध्याय तपस्वी शैक्षकलान गण कुल संग साधु मनोज्ञानां वाचनं प्रच्छनाम प्रेक्षाम्नाय धर्मोपदेशाः बाह्याभ्यन्तरोपध्योः उत्तम संगननस्यैकाग्र चिंता निरोधो ध्यान मांतर मुहूर्तात् आर्त रौद्र धर्म्य शुक्लानि परे मोक्ष हेतु आर्तमनोज्ञस्य संप्रयोगे तद्विप्रयोगाय स्मृति समन्वाहारः विपरीतं मनोज्ञस्य वेदनायाश्च निदानञ्च तदविरत देशविरत प्रमत्त संयतानां हिंसा नृतस्तेय विषय संरक्षणेभ्यो रौद्रमविरत देशविरतयोः आज्ञापाय विपाक संस्थान विचयाय धर्म्यं शुक्ले चाते पूर्वविदः परे केवलिनः पृथक्त्वैकत्व वितर्क सूक्ष्म क्रिया प्रतिपादि विपरीत क्रिया निवर्तिने त्रेक योगा योगा योगानाम् एकाश्रय सवितर्क विचारे पूर्वे अविचारं द्वितीयं वितर्कः श्रुतं विचारोर्थ व्यंजन योग संक्रांतिः सम्यक् दृष्टि श्रावक व्यर्थानंत वियोजक दर्शन मोह क्षपकोप शमकोप शांत मोह क्षपक क्षीण मोह जिनाः क्रमशो संख्ये गुण निर्जराः पुलाक बकुश कुशील निर्ग्रंथ स्नातका निर्ग्रंथाः संयमश्रुत प्रतिसेवना तीर्थलिंगलेशोपपाद स्थान विकल्पतः साध्याः इति तत्त्वार्थ सूत्रे मोक्ष शास्त्रे नवमोऽध्यायः। नमो नमः। मोहक्षयाज्ञान दर्शना वर्णांतराय क्षयाच्च केवलम् अंत हेतु भाव निर्जनाभ्यां कृष्ण कर्म विप्रमोक्षो मोक्षः औपशमिकानि भव्यत्वानांच अन्यत्र केवल सम्यक्त्व ज्ञान दर्शन सिद्धत्वेभ्यः तदनंतर मूर्ध्वं गच्छत्यालोकान्तात् पूर्वक प्रयोगादसंगत्वात् बन्धच्छेदात् तथा गति परिणामाच्च आवित्त कुलाल चक्रवत् व्यपगत लेपालाम्बु वदेरण्ड बीज वदग्निशिखावच्च धर्मास्तिकाया भावात् क्षेत्र काल गति लिंग तीर्थ चारित्र प्रत्येक बुद्ध बोधित ज्ञानावगाहनांतर संख्याल्प बहुत्वतः साध्याः इति तत्त्वार्थ सूत्रे मोक्ष शास्त्रे दशमोऽध्यायः। नमो नमः। अक्षर मात्र पदस्वरहीनं व्यञ्जन संधि विवर्जित रेफं साधु विरत्रमक्षमितव्यं को न विमुह्यति शास्त्र समुद्रे दशाध्याये परिच्छिन्ने तत्त्वार्थे पठिते सति फलं स्यादुपवासस्य भाषितं मुनिपुङ्गवैः तत्त्वार्थसूत्रकर्तारौ कृद्धपिच्छोपलक्षितम् वन्दे गणीन्द्रसञ्जात उमास्वामी